शीतलाष्टकम् ओमस्य श्री शीतलाष्टक स्तोत्रस्य महादेव ऋषिः अनुष्टुप छन्दः शीतला देवता लक्ष्मी बीजम् भवानी शक्तिः सर्व विस्फोटक निवर्तये जपे विनियोगः। ईश्वर उवाच वन्देहं शीतलां देवीं रासभस्तां दिगंबरां मार्जनीकलशोपेतां शूरपालंकृत नमस्कृतां वन्देहं शीतलां देवीं सर्वरोगभयापहां यामासाध्य निवर्तेत विस्फोटक भयं महात् शीतले शीतले चेति यो ब्रूयात पीडित विस्फोटक भयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वा मुदक मध्ये तो धृत्वा पूजयते नर विस्फोटक भयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पोतिगन्धयुतस्य च प्रणश्च चक्षुषा पुंसस्त्वामाहुर्जीवनौषधम् शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोट वदीर्णानां त्वमेकामृतवर्षिणी गलगण्ड गृहारोगा ये चान्ये दारुणा नृणां तदन्नोध्यानमात्रेण शीतले यन्ति संक्षयम् न मंत्रो नौषधम् तस्य पापरोगस्य विद्यते त्वामेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तु सदृश्यं नाभेरन्मध्य संस्थितां यस्त्वां संचितयेद्देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नर प्रपठे सदा विस्फोटक भयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धा भक्ति समन्विते उपसर्ग विनाशाय परं स्वस्तैनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्दात्री शीतलाये नमो नमः रासभोगर्धवस्यैव खरो वैशाखनन्दन शीतलावाहनस्यैव दुर्वाकन्दनिकृन्तनन् एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुढ न जायते शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वै। इति श्रीस्कन्दपुराणे शीतलाष्टकस्तोत्रं सम्पूर्णम्।